चक्षुश्चक्षुश्चक्षुः तेजस्थिरो भव मां पाहि पाहि त्वरितं चक्षुरोगान् शमय शमय मम जातरूपं तेजो दर्शय दर्शय यथाहं अंधो न स्याम् तथा कल्पय कल्पय कल्याणं कुरु कुरु यानि मम पूर्वजन्मोपार्जितानि चक्षुः प्रतिरोधक दुष्कृतानि सर्वाणि निर्मूलय निर्मूलय ॐ नमः चक्षुस्तेजोदात्रे दिव्याय भास्कराय ॐ नमः कल्याणकराय अमृताय ॐ नमः सूर्याय ॐ नमो भगवते सूर्याय अक्षितेजसे नमः केचरा महते नमः रजसे नमः तमसे नमः असतो मा सद्गमय तमसो भगवाञ्शुचिरूपः हंसो भगवाञ्शुचिप्रतिरूपः यैमां चाक्षुष्मतीं विद्यां ब्राह्मणो नित्यमधीते न तस्य अक्षिरोगो भवति न तस्य कुले अन्धो भवति अष्टौ ब्राह्मणान् ग्राहयित्वा विद्या सिद्धिर्भवति विश्वरूपं घृणिनं जातवेदसं हिरण्मयं पुरुषं ज्योतिरूपं तपन्तं सहस्ररश्मिशतधा वर्तमानः पुरः प्रजानाम् उदयत्येष सूर्यः ॐ नमो भगवते आदित्याय